राम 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 सर्वेभ्यः सुप्रभातम्। गतवर्गे वयं काव्यकथायां तत्र रामायणपर्यन्तं कथां ज्ञातवन्तः। अद्य ततः अग्रे पश्यामः। आदौ मङ्गलं कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ब्रवीमि संस्कृतं वाचा, ध्यायामि संस्कृतं हृदा, कुर्वे सेवां च कायेन, वन्दे संस्कृतमातरम्। यो नरः संस्कृतव्योम्नि, ह्यालयं रमते मुदा, संस्कृतिं चैव संस्कारं, विन्दते नात्र संशयः। सर्वेषां सुप्रभातम्। एतावता वयं किं किं ज्ञातवन्तः काव्यकथायाम् इत्युक्ते, दिलीपस्य शापवृत्तान्तः, सिंहदिलीपयोः संवादः, नन्दिन्याः वरप्रसादः, रघुदेवेन्द्रयोः युद्धं, रघुमहाराजस्य त्यागः, अजमहाराजः, दशरथस्य शापः, रामायणम् इति एतान् अंशान् एतादृशसन्दर्भाः रघुवंशे कथं तत्र सन्ति इति अस्माभिः ज्ञाताः। अद्य कुशः कुमुद्वती च रामस्य पुत्रौ लवकुशौ, तत्र कुशस्य विषये अद्य ज्ञास्यामः। एवमेव रघुवंशस्य अवनतिः कथं जाता इत्यपि वयं पश्यामः। वेङ्कटरमण महोदय। राम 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 महोदय। राम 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 राम। नृपः कुशः कुशवदी नगरे वसति स्म। कदाचित् राजभवने कुशः रात्रौ शयने आसीत्, किन्तु प्रबन्धः एव आसीत्। तथा अयोध्याया अधिदेवता तथा आगच्छति। कुशाम् अदृश्य वदति, पुर अयोध्यायां मार्गे नूयर्णां दावनि नूपुराणां दावनि नूपुराणां ध्वनिः श्रूयते स्म। इदानीं शृगालानाम् अमङ्गलरवः श्रूयते। गवाक्षः कृमितन्तुजालैः आगच्छतः एवं आचारिताः एवं अयोध्या नगरे मरुभूपेः अधस्वयं अवस्थां प्रभवतीम्। अतः पुनः आगत्य तत्रैव भवान् वसतु इति। धन्यवादः महोदय। धन्यवादः। अत्र रामस्य अनन्तरं तस्य पुत्रः कुशः तत्र तस्य पट्टाभिषेकः क्रियते। सः कुशावती इति नगरे वसति स्म। एवं कदाचित् रात्रौ शयनं कुर्वन् आसीत्।
तदानीं परन्तु प्रबुद्धः जागृतः एव आसीत्। निद्रा न आगता, किन्तु सः जागृतः आसीत्। किं भवति तदानीम्? अयोध्यायाः अधिदेवता आगच्छति। आगत्य किं वदति कुशं? कुशमहाराजा, पूर्वम् अयोध्यायां नूपुराणां ध्वनिः श्रूयते स्म। नूपुरम् एङ्क्लेट्स्, तेषां ध्वनिः श्रूयते स्म। इदानीं शृगालानाम् अमङ्गलरवः, शृगालाः जैकल्, तेषाम् अमङ्गलरवः नाम तेषां क्रन्दनध्वनिः श्रूयते। क्रन्दनध्वनिः कदापि उत्तमं न भवति, अतः अमङ्गलरवः इति उच्यते। तेषां शृगालानां क्रन्दनध्वनिः श्रूयते। अपि च गवाक्षाः, गवाक्षः इत्युक्ते वातायनम् इति अर्थः। तेषां कीदृशी अवस्था अस्ति इति वर्णयति। कथमस्ति? सर्वं जालैः शुद्धं नास्ति, कृमितन्तुजालैः, बहु अत्र कोऽपि न वसति इतिवत्, तथा अशुद्धं जातमस्ति, स्वच्छं नास्ति। अतः कथम् अस्ति इत्युक्ते यत्र जनाः वस्तुं न शक्नुवन्ति, तथा मरुभूमिः यथा भवति तादृशी अवस्था अयोध्यायाः जाता अस्ति। अतः भवान् पुनः अत्रैव अयोध्याम् आगच्छतु, तत्र वासं करोतु इति अयोध्यायाः अधिदेवता वदति। अतः कुशः किं करोति? स्वर्णा भगिनी। राम राम भगिनी। राम राम राम। ततः कुशः शिल्पिभिः अयोध्यां नवीकृत्य तत्रैव वासम् अकरोत्। कुशः कदाचित् सरयूनद्यां जलक्रीडां कृत्वा तटम् आगतवान्। तस्य हस्ते जैत्राभरणं नाम वलयम् आसीत्, किन्तु तत् जले एव प्रभृष्टम् आसीत्। तत् आभरणं जनकेन रामेण दत्तम् आसीत्। आभरणस्य अन्वेषणार्थं कुशः बहु प्रयत्नं कृतवान्, किन्तु आभरणं न लब्धम्। केनपि अपहृतम् इति मत्वा गरुडास्त्रं विमोक्तुं कुशः सन्नद्धः अभवत्। धन्यवादः भगिनी। धन्यवादः। अतः किं करोति कुशः? सः बहु अयोध्यायाः नवीकरणाय नवीकरणं कर्तुम् इच्छति। अतः अयोध्याम् आगच्छति। तत्र आदौ स्वच्छतादिकं कृत्वा पुनः शिल्पिनां साहाय्येन तस्य यत्र यत्र तेषां कार्यस्य अपेक्षा अस्ति तत्र सर्वं समीकृत्य तत्रैव वासं करोति। एवं कस्मिंश्चित् दिने सः जलक्रीडां कृत्वा आगच्छति। सरयूनदीं गत्वा जलक्रीडां कृत्वा आगच्छति। तदानीं तस्य वलयं नाम कङ्कणम् इति अर्थः, अथवा किं ब्रास्लेट् इति यदुच्यते तत् स्वीकर्तुं शक्यते। तत् नष्टं भवति। सः तत् केन दत्तम् आसीत्? रामेण दत्तम् आसीत्। तस्य नाम जैत्राभरणम् इति। अतः सः नष्टं खलु, पित्रा दत्तं खलु, अतः बहु अन्वेषणं करोति तस्य, परन्तु सः न प्राप्नोति। अतः चिन्तयति कोऽपि तत् आभरणम् अपहृतवान् इति विचिन्त्य गरुडास्त्रं प्रयोगं कर्तुं गच्छति। यदा गरुडास्त्रं प्रयोक्तुं गच्छति तदानीं कोऽहं महोदय? नमो नमः भगिनी। नमस्ते। तदा नागलोकस्य राजा कुमुद्वत्या सह आगच्छति। श्रूयते वा? श्रूयते। कुशं प्रति, राजन्, इयं कुमुद्वती मम अनुजा, सा कन्दुकेन क्रीडन्ती आसीत्। तदा भवतः चैत्राभरणम् आसादितवती।
अतः इदं जैत्राभरणं कन्यारत्नं च स्वीकुरु इति कृतवान्। अनन्तरं कुशः कुमुद्वतीं परिणीतवान्। कुशस्य कुमुद्वत्याः च अतिथिनाम पुत्रः जातः। धन्यवादः महोदय। धन्यवादः। किं भवति तदानीं यदा सः कुशः गरुडास्त्रं प्रयोक्तुम् उद्युक्तवान् सन्नद्धः जातः तदानीं किं भवति? नागलोकस्य राजा अस्ति कुमुदः। सः तत्र आगच्छति। कथम् आगच्छति? कुमुद्वत्या सह आगच्छति। कुमुद्वती का इत्युक्ते कुमुद्वती नागराजस्य कुमुदस्य अनुजा अस्ति। सः कथां वदति, राजन् किं जातं? मम अनुजा एषा कुमुद्वती कन्दुकेन सह क्रीडन्ती आसीत्। तदानीं सा भवतः यत् आभरणम् अन्विष्यमानम् अस्ति जैत्राभरणं तत् सा प्राप्तवती, आसादितवती इत्युक्ते प्राप्तवती इति अर्थः। अतः एतत् आभरणं स्वीकरोतु। पुनश्च कन्यारत्नम् अत्र कुमुद्वती कन्यारत्नम् अस्ति, तामपि भवान् स्वीकरोतु इति वदति। अतः कुशः किं करोति? अस्तु इति जैत्राभरणं स्वीकरोति। कन्यारत्नं या अस्ति कुमुद्वती तां परिणयं करोति। तया सह कुशस्य परिणयः भवति, विवाहः भवति। एवं ततः परं किं भवति? तयोः कुशस्य कुमुद्वत्याः च पुत्रः जायते। तस्य नाम किम्? अतिथिः इति। अतिथिः कथम् आसीत् इति अत्र वर्ण्यते। पार्वती भगिनी। नमस्ते महोदय। नमस्ते। अतिथिः सकलकलासु पारङ्गतः। कदाचित् कुशः युद्धे देवानां साहाय्यं कर्तुं देवलोकं गतवान्। तत्र दुर्जय नामकेन राक्षसेन सह युद्धम् अकरोत्। यद्यपि युद्धे दुर्जयः मृतः, किन्तु तस्मिन्नेव युद्धे कुशः अपि मृतः। पत्नी कुमुद्वती चितारोहणं कृतवती। ततः सर्वे अमात्याः मिलित्वा पुत्रस्य अतिथेः पट्टाभिषेकं कृतवन्तः। धन्यवादः। धन्यवादः भगिनी। ततः अतिथिः तस्य अपि विद्याभ्यासार्थं वयः जातः। एवम् आरब्धवान्, विद्याः अध्ययनम् आरब्धवान्। तदानीं सः शीघ्रं पठति स्म। अतः बह्व्यः कलाः तेन प्राप्ताः आसन्। एवं कुशः किं पिता, अतिथेः पिता कुशः किं करोति? देवानां साहाय्यं कर्तुं सः देवलोकं गच्छति। तत्र दुर्जयः इति कश्चन राक्षसः तत्र युद्धार्थं तेन सह कुशेन सह युद्धं कर्तुम् आगच्छति। कुशः राक्षसं मारयति, परन्तु दुरादृष्टवशात् कुशः अपि तस्मिन् युद्धे मरणं प्राप्नोति। ततः एतां वार्तां पत्नी कुमुद्वती ज्ञास्यति। सा किं करोति? चितारोहणं करोति। ततः सर्वे अमात्याः, आचार्याः सर्वे मिलित्वा किं चिन्तयन्ति? अस्तु, इदानीं प्रजानां रक्षणार्थं कश्चन योजनीयः इति विचिन्त्य ते पुत्रं, कुशस्य पुत्रम् अतिथिं तत्र राज्यभारे नियोजयितुम् इच्छन्ति। अतः तस्य पट्टाभिषेकं कुर्वन्ति। अस्तु, प्रश्नानाम् उत्तरं स्वर्णा भगिनी। गवाक्षाः कैः आच्छादिताः? गवाक्षाः कृमितन्तुजालैः आच्छादिताः। सम्यक्। कुशस्य वलयस्य नाम किम्? कुशस्य वलयस्य नाम जैत्राभरणम् इति। परिणीतवान् इति उपयुज्य वाक्यं रचयत। परिणीतवान्। रामः
धनुर्युद्धे परिणीतवान् आसीत्। तत्र प्रवीणः भिन्नः, हा, परिणीतवान् इत्युक्ते विवाहं कृतवान् इति विवाहम्। अर्थः। कः कां विवाहं कृतवान् अथवा परिणीतवान्? रामः सीतया परिणीतवान्, सीतां। सीतां परिणीतवान्। सम्यक्। अत्र वाक्यद्वयं दर्शितं मया। रामः सीतां परिणीतवान् अथवा कुशः कुमुद्वतीं परिणीतवान्। कुशः केन सह युद्धम् अकरोत्? I forgot the name. कुशः केन दुर्जय। दुर्जयेन सह युद्धम् अकरोत्। दुर्जय नामकेन राक्षसेन। कुमुद्वती कुशस्य भार्या पत्नी आसीत्। अस्तु। ओ, तत्र उत्तरद्विविधमपि शक्यते। किं नागराजस्य कुमुदस्य अनुजा अथवा कुशस्य पत्नी इत्यपि शक्यते। धन्यवादः भगिनी। धन्यवादः। सुब्रह्मण्यन् महोदय। राम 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 भगिनी। राम राम राम। रघुवंशस्य अवनतिः। अमात्याः अतिथिमहाराजस्य पट्टाभिषेकं कृतवन्तः। अतिथिः उदारपुरुषः। सः पट्टाभिषेकसमये कारागृहे स्थितानां जनानां विमोचनं कृतवान्। पञ्जरे स्थितानां शुकानाम् अपि विमोचनं कृतवान्। तस्य परिजनेषु प्रजासु सचिवेषु च अतीव आदरः। विवादेषु स्वयम् एव धर्मासने उपविशति स्म। उचितं न्यायनिर्णयं प्रकटयति स्म। अनृतं तु स्वप्नेऽपि न उक्तवान्। योग्ये एव दानं कृतवान्। धन्यवादः महोदय। धन्यवादः भगिनी। एवम् अतिथिः कथम् आसीत् इति अत्र उच्यते। सः अपि सकलविद्या पारङ्गतः इति ज्ञातवन्तः। पुनः उदारपुरुषः आसीत्। स्वस्य पट्टाभिषेकः यदा जातः सः बहुविधान् कार्यान् कृतवान्। किं किं कृतवान्? ये कारागृहे आसन् तेषां विमोचनं, बन्धनात् विमोचनं कृतवान्। शुकानां पञ्जरे केज् मध्ये याः पक्षिणः आसन् तेषां शुकानाम् अपि विमोचनं कृतवान्। एवमेव परिजनेषु, सेवकेषु, प्रजासु, सचिवेषु, मन्त्रिभिः सह एवं बहु आदरेण गौरवभावनया सः व्यवहरति स्म। एवमेव यत्र विवादाः भवन्ति स्म अथवा यत्र न्यायनिर्णयः अपेक्षितः तादृशेषु सन्दर्भेषु स्वयं तत्र भागं गृहीत्वा एवं भवेत्, एवं न भवेत् इत्यादिकं सः मार्गदर्शनं करोति स्म। अपि च अनृतं तु कदापि न उक्तवान्। एवं योग्ये एव यत्र दानकरणेन उत्तमं फलं सः अपि प्राप्नुयात्, यः दानकर्ता भवति तेनापि उत्तमं फलं प्राप्येत, तथा योग्ये एव दानं कृतवान्। अपि च किं कृतवान्? शौर्यरहिता नीतिः प्रयोजनाय न भवति। नीतिरहितं शौर्यं पशुचेष्टावत् भवति। अतः अतिथिचक्रेश्वरः नीतिं शौर्यं च यथोचितम् अनुसृतवान्। सः प्रतिदिनं मन्त्रिभिः सह मन्त्रालोचनं करोति स्म। तथापि मन्त्रालोचनं गुप्तं भवति स्म। एवं सामदानभेददण्डैः अतिथिचक्रेश्वरः राज्यं परिपालितवान्। स्वर्गस्य देवेन्द्रः इव भूलोकस्य चक्रेश्वरः अभवत्। रघुवंशस्य नृपाः शैशवे विद्याम् अधीतवन्तः। अत्र किमुच्यते? अतिथिमहाराजस्य कथं सः प्रजाः पालितवान्, तस्य राजनीतिः कीदृशी आसीत् इत्यादिकम् अत्र उच्यते। सः किं, तस्य मुख्यम् उद्देश्यं किम् आसीत्?
शौर्यरहिता नीतिः यदि अस्ति तर्हि तस्य प्रयोजनमेव नास्ति। नीतिरहितं शौर्यमस्ति चेत् तत् कथं भवति? पशुचेष्टावत् भवति। यथा पशवः किं कुर्वन्ति? गच्छन्ति, तृणादिकं चरन्ति, पुनः आगत्य गोष्ठे पुनः तेषामेव चर्वितचर्वणं कुर्वन्ति। अतः नीतिः शौर्ये भवेत्। यत्र शौर्यमस्ति तत्र नीतिः, एवम् उभयोः अपेक्षा अस्ति इति सः विचिन्त्य उभयमपि नीतिं शौर्यमपि यथा उचितं, यत्र यत्र अपेक्षा अस्ति तयोः तदनुगुणं सः द्वयमपि अनुसृतवान्। एवं सः मन्त्रिभिः सह अग्रे राज्यस्य कथं परिपालनं करणीयं, तत्र कीदृशाः व्यवस्थाः आनेतव्याः इत्यादिकं प्रतिदिनं सः किं करोति स्म? चर्चां करोति स्म मन्त्रिभिः सह। तथापि प्रतिदिनं चर्चा क्रियते चेदपि तत् गुप्तं रहस्यरूपेण एव भवति स्म। तस्य किं रहस्यस्य उद्घाटनं वा तथा किमपि न भवति स्म। अपि च सामदानभेददण्डैः यदि प्रजाभिः वा अथवा राजसभायां विद्यमानैः कैः अपि दोषः आचरितः चेत् तान् सामदानभेददण्ड इति चतुरुपायैः सः किं तत्र दोषः क्रियते चेत् तस्य कृते किं पश्चात्ताप निवारणार्थम् अथवा तस्य दोषस्य परिमार्जनार्थम् एतादृशैः उपायैः सः राज्यं पालितवान्। एवमेव कथम् आसीत् अतिथिमहाराजः इति चेत् यथा देवलोके देवेन्द्रः राराजते तद्वत् सः भूलोके राराजते स्म इति वदन्ति। एवं रघुवंशे बहवः ये राजानः आगताः ते सर्वे सकलकलासु सर्वासु विद्यासु अपि पारङ्गताः आसन्। किमर्थं तथा इति चेत् शैशवे एव बाल्यकाले एव तेषां शिक्षणम् आरब्धमासीत्, अतः तथा ते पारङ्गताः आसन्। यौवने सुखम् अनुभूतवन्तः। यस्मिन् वयसि अध्ययनं करणीयं तस्मिन् वयसि अध्ययनं कृत्वा यौवने सुखम् अपि अनुभूतवन्तः। यदा वृद्धावस्था प्राप्ता तदानीं वानप्रस्थाश्रमं स्वीकृतवन्तः। केचित् नृपाः योगेन शरीरपरित्यागमपि कृतवन्तः। केचन यथा तत्र पुत्राय पट्टाभिषेकं कृत्वा योगमार्गेण देहपरित्यागं कृतवन्तः इति पूर्वं कथासु ज्ञाता अस्माभिः। तथापि कृतवन्तः। इत्थं रघुवंशस्य नृपाः राज्यं प्रजाः च योग्येन मार्गेण परिपालितवन्तः। अतिथिचक्रेश्वरात् 20तमः सुदर्शनो नृपः। अतिथिमहाराजस्य अनन्तरं आफ्टर् अतिथिमहाराजा the 20th king was Sudarshana. So his name was Sudarshana. ततः 20तमः तत् अवल् मनसि निधातव्यम्। तस्य अनन्तरं सुदर्शनमहाराजः किं करोति? सुदर्शनः स्वपुत्रम् अग्निवर्णम् अभिषिच्य तपः कर्तुं नैमिषारण्यं गतवान्। अग्निवर्णः रघुकुले निकृष्टः नृपः। सुदर्शनः किं करोति? सः अपि किञ्चित् कालं राज्यभारादिकं दृष्ट्वा पुत्रम् अग्निवर्णं पट्टाभिषेकं तस्य कृते पट्टाभिषेकं कृत्वा सः अपि तपः कर्तुं गच्छति। अयम् अग्निवर्णः यः अस्ति सः रघुकुले निकृष्टः। यथा एते रघुतः कुश सुदर्शनपर्यन्तं यथा ते राज्यभारं कृतवन्तः तथा एषः राज्यभारं न कृतवान्। अतः निकृष्टः राजा इति अत्र उच्यते। तर्हि किं कृतवान्? कथम् आसीत् अग्निवर्णः इति चेत् तं द्रष्टुं यदा जनाः आगताः
तदा सः बहिः पादद्वयं दर्शितवान्। जनाः किमर्थम् आगच्छन्ति राज्ञः मुखदर्शनेन? तेषामपि सन्तोषः भवति, परन्तु सः तदा किं कृतवान्? पादं दर्शितवान्। सदा कामासक्तः, अन्तःपुरे सर्वम् आयुः यापितवान्। प्रजानां रक्षणं तस्य इष्टं न आसीत्। ततः क्षयरोगेण पीडितः अभवत्। यौवने एव रोगात् मृतः। मरणसमये तस्य पत्नी गर्भिणी आसीत्। अतः सचिवाः गर्भस्थशिशोः एव अभिषेकं कृतवन्तः। ततः राज्ञी एव सचिवानां साहाय्येन प्रजापालनं कृतवती। अतः किम् अयम् अग्निवर्णः कथं बहु निकृष्टः इति उच्यते। सदा प्रजानां रक्षणविषये अवधानम् अदत्वा सर्वदा अन्तःपुरे एव स्वस्य जीवनं यापितवान्। ततः क्षयरोगेण पीडितः सः मरणं प्राप्नोति। ततः तस्य पत्नी एव प्रजापालनं करोति इति। एवं रघुवंशस्य अवनतिः सञ्जाता। पार्वती भगिनी। अदितिः कस्य पुत्रः? अदितिः कुशस्य पुत्रः। राजा अदितिः किं किं यथोचितम् अनुसृतवान्? विवादेषु स्वयमेव धर्मासने उपविशति स्म। उचितं द्वयं किं मुख्यमासीत्? द्वयं किं मुख्यमासीत्? नीतिः। अस्तु, पठतु भगिनि, उत्तरं पठतु। राजा अदितिः नीतिं शौर्यं च यथोचितम् अनुसृतवान्। राजा सुदर्शनः कुत्र गतवान्? नैमिषारण्यं। राजा सुदर्शनः नैमिषारण्यं गतवान्। अग्निवर्णः कीदृशः राजा आसीत्? अग्निवर्णः निकृष्टः राजा आसीत्। अत्र उत्तरं द्वेधा अपि कर्तुं शक्यते। एकं निकृष्टः इति, अथवा तस्य विशेषणं कथं, कामासक्तः, रोगपीडितः, तदपि कर्तुं शक्यते। राजा इत्यस्य पर्यायपदानि लिखत। नृपः, उत्तरं भूपति, नृपः, भूपतिः, प्रजापालकः, क्ष्माभृत् इत्यादि। धन्यवादः। अत्र इतोपि पर्यायपदानि सन्ति। पर्यायपदद्वयं लिख्यते चेदपि अलं भवति। एवम् एतावता किं ज्ञातवन्तः? काव्यकथा इत्यस्य क्षम्यतां 9-10 विषये ज्ञातवन्तः। ततः प्रश्नपत्रं किञ्चित् पश्यामः।